समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः गणानां त्वा गणपतिवं हवामहे प्रियाणां त्वा प्रियपतिवं हवामहे निधीनां त्वा निधिपतिवं हवामहे वसो मम हमनानि गर्वधमा त्वमजासि गर्वधम्मा अम्बे अम्बिके अम्बालिके नमानयति कसनः सुभद्रिकाम्बीलवासनिं श्रेष्ठदे लक्ष्मी सपद्याम्बहोरात्रे पारस्यै नक्षत्राणि लोपमस्मिनो व्यातं मयि खानमों मयि खान सर्वलोकं मयि खान मनुच्चारण करिए श्रीमन्महागणाधिपतये नमः लक्ष्मी नारायणाभ्यां नमः महेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सचितपुरन्द्राभ्यां नमः मात्रे पितृ चरणकमलेभ्यो नमः गुरुचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः रामदेवताभ्यो नमः देवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः एतत् प्रधान देवता भूर्भस्व भगवते शिवगं सपरिवारेभ्यो नमः भगवते शाम्बसदा शिवाय नमः श्रीशम्बिकाभ्यां नमः नामजतेन पवित्रेण सूर्य सरस्वती तस्य ते पवित्रपदे पवित्रभूतस्य यत्कामः पुण्यस्तच्छके यम्मा हरिः यम्मा या कृतेन रजता प्रथमानो निवेशयन्न वृतं व्रतं च हिरण्येन सविता रथेन देवो याति भुवनानि पश्यन्न सूर्याय नमः सूर्यादिदेवताभ्यो नमो नमः या गच्छत ह्य तिष्ठत सुपतिष्ठतो भव चत्वारं विलं प्रक्षिप्यः ॐ एतावान् समहिमातो ध्यायान् सपोरुखः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिभिः त्रिपादोर्ध उदयत्पुरुषः पादोऽसेह भवत्पुनः पञ्चामृतं पञ्चदद्यः सरस्वतीमपि यन्ति सदोषसः सरस्वती तु पञ्चदासो देशे भवसरिता शुद्धजल शुद्धबालः सर्वशुद्धबालो मणिबालसयासिनः सीताक्षोरुद्राय पशुपतये करणाय माय बलिता रौद्राणघोरोपाः पर्जन्याः वसोः पवित्रमसि सहस्रधारं मा वसोः पवित्रमसि सहस्रधारं मा देवसविता पुनातु वसोः पवित्रेण शतधारेण शतवा कामदुक्षः बृहत्पदेर्द्वामोखधे सोमो राजा विवाच मे माकाश मे दिलगाच मे मोकाच मे कल्वाच मे प्रियगवच मे श्यामाकाश मे नीवाराच मे गोधमास मे मसुरास मे नगीनकल्पन्तां बिल्मिने च कवचिने च नमो भविने च वरुधिने च नमः शोदाय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नादरोहन्ति परुखः परुखस्वरे एवानो दोर्भे प्रधनो सहस्रेण शतेन च आपो भवन्तु पीतये सङ्गारभिस्रवन्तु नोवाचन्दनमेव च वीरेणादो देवामसा शान्ति प्रियक्षमेयं ददामहे सुगन्धिं सुचिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् पूर्वस्वां श्रीरुद्राभ्यो नमः धूपदीपपूजापयामि सीतं दर्शनं देवोऽद्योः समस्तनाथनाथो विविधः श्रोता तथा लोकान्
देवताभ्यो भगवान की जल दिया जाए ओम सहस्रशीर वेदगुं सर्वं यथोतं यत् भाव्यं उदामृतवशेषानो जदन्नेनातिरोहति तावानस्य महिमा तो जायन् सपूरुकः पादस्य विश्वाभूतानि त्रिपादशामृतं दिवे विवादोर्धौ दैत्पुरुकः पादो देहा भवतुनः शासनानसने अभिततो विराजजायत विराजो यदि पुरुषः सजातो यद्यरिततपसाजो विमतो पुरात्माविर्यासभूतः संवृतं बृहदाज्यं मापसंस्थाञ्चके वायुव्यानारण्याग्रामासरे स्वायज्ञासबहुतरिचः रामानि जगिरे छन्दागुंसि जगिरे तस्मायजु तस्मात् लजायत तस्मात् स्वायजायन्त एकेषु अयावतः गावो हरगिरे तस्मात् जाता अजावयः तय्यजं बहिर्जिप्रोक्षं पुरखण्डानं कृतः तेन देवा अजयन्त साध्यादिकयसये पुरखं गदलोकं धाम कल्पयन्नामकं किमचाचेत् किं बाहो